दुर्गे जय जय दुर्गे जय जय दुर्गे जय जय दुर्गे जय जय दुर्गे ओम शक्ति ओम शक्ति ओम शक्ति मैक बकरा ओम शक्ति ओम शक्ति ओम शक्ति ओम शक्ति ओम शक्ति अतध्यायागश्च पुरुषः पादो अस्येह भवात्मनः तदा विश्वन्यक्रामद साधनानदने अभि तस्मात् विराडजायत विराजो अधिपुरुषः सजातो आश्चर्यश्चतः पश्चाद्भूमे माधवपुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वतः वसन्तो अस्यासीताध्यम् ग्रीष्मयज्ञशरद्धविः सप्तस्यासन्वरिदयः त्रिसप्तदमिदकृता देवायज्ञं तन्वान अबद्धं पुरुषं वशं तं धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वां प्रतिदत्सदस्रः त्वमेवं वेद्वा नमृदह्य भवते नान्यः पन्नो अयनाय विद्यते यज्ञेन यज्ञमयज्ञासन्न तेहनागं महिमानस्य जन्ते यत्र पूर्वे सत्या सन्ति देवाः हभ्यः सम्भूतः पृथिव्यैरथस्य विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं वरुषो महान्तो आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विदित्य धीराः नामानि कृत्वा अभिवदन्यदास्ते बहुधा विजायते तस्य धीरा परिजानन्त योनिम् परेतेनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मये रुजं ब्राह्मीं जनयन्तः देवश्च पत्नो अहोरात्रे पारस्व नक्षत्राणि रूपो अश्विनो व्याप्तो इष्टं मनिषाणः अमं मनिषाणः सर्वं मनिषाणः ॐ दश्चम्योरावृणीमहे घातं यज्ञाय घातं यज्ञपदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मे सिञ्चदुष्पदे ॐ श्यां दिश्यां दिश्यान्तिः ॐ शक्ति ॐ शक्ति ॐ शक्ति ॐ शक्ति ॐ शक्ति ॐ शक्ति ग्रामशक्ति सीतालम्म तल्लिगे ग्रामशक्ति सीतालम्म तल्लिगे ग्रामशक्ति सीतालम्म तल्लिगे ग्रामशक्ति सीतालम्म तल्लिगे ग्रामरक्षकाय स्वामिगे ग्रामरक्षकाय स्वामिगे ग्रामरक्षकाय स्वामिगे ग्रामरक्ष बोधराज स्वामिगे ग्रामरक्ष बोधराज स्वामिगे आगभावनि मातको